सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भारत कानडा नयतन्त्रबन्धस्य समीकरणस्य सूचनां दत्त्वा कानडा प्रधानमन्त्री मार्क कार्नी महोदयः भारत प्रधानमन्त्रिणं श्री नरेन्द्र मोदी महोदयं G7 शिखर सम्मेलने आमन्त्रणं कृतवान् अस्ति। G7 शिखर सम्मेलने मम आमन्त्रणे अहं सन्तुष्टः अस्मि। मम कृतज्ञतां प्रकाशयति च। परस्पर बहुमानद्वारा ताल्पर्यद्वारा च भारत कानडा राष्ट्रे वर्धित वीर्येण प्रवर्तयेताम् इति श्री नरेन्द्र मोदी महोदयः एक्स माध्यमे अभिप्रैति स्म। खालिस्तान नेतुः हरदीप सिंह निज्जर महोदयस्य हत्यायाः पश्चात् भारतराष्ट्रस्य कराळहस्तः एव आसीत् इति पूर्व प्रधानमन्त्री जस्टिन् ट्रूडो महोदयः आरोपितवान्। अतः एव भारत कानडा बन्धे शैथिल्यम् अजायत च। निर्दिष्ट अंगमाली शबरिगिरी रेल मार्गः केरळराज्यस्य समग्र विकसने नूतन अध्यायं रचयति इति हिल इंटेग्रेटेड विकसन मुख्य कार्यदर्शी श्री अश्वन्त भास्कर प्रस्तौति स्म। पर्यटन वाणिज्य तीर्थाटन प्रभृति समस्त मेखलासु प्रवेष्टुं केरळराज्यं प्रभवति। समान्तरे शबरिगिरि विमानपत्तन आगमनात् परं लोकभूचित्रे केरळराज्यस्य महनीयं स्थानं लभेत इति च सः प्रस्तौत्। अधुना शबरिगिरि रेल्मार्गः एरुमेलि निस्थानं यावत् अस्ति। रेल्मार्गः विഴിഞ്ഞം नौनिस्थानं यावत् दीर्घीकरोति चेत् केरळराज्यस्य समग्रविकासे पर्याप्तं भविष्यति इति प्रत्याशा स्वयं प्राकटयत्। धन्यवादः।